नमो नमः। आचार्य प्रथम वर्षस्य वैयाकरणभूषणसार ग्रंथस्य संख्या विवक्षा निर्णय प्रकरणम् आदाय पुनः भवतां समेषां समक्षम् अहं समुपस्थितः। इतः पूर्वम् अभेदैकत्व संख्या विषये भवन्तः पठितवन्तः। तत्र कपिञ्जलान् आलभेत इति वाक्यं समागतं। कपिञ्जलान् आलभेत इत्यत्र तत्त्वसंख्यायाः विवक्षितत्वम् अस्माभिः दृष्टम्। उपस्थितपरित्यागे न किञ्चित् प्रमाणम्, अतः उपस्थितायाः तत्त्वसंख्यायाः तत्र विवक्षितत्वम् अस्माभिः दृष्टम्। अतः कुत्र संख्यायाः विवक्षितत्वं कुत्र संख्यायाः अविवक्षितत्वम् इति निर्णेतुम् इदं प्रकरणम् आवश्यकम्। अतएव अभेदैकत्व संख्या प्रकरणानन्तरं संख्या विवक्षा प्रकरणं प्रदीयते कौण्डभट्टेन। अत्र मतद्वयं वर्तते। एकं मतं मीमांसकानाम्, अपरञ्च मतं वैयाकरणानां। मीमांसकानाम् इदं मतमस्ति संख्या विषये। ते मीमांसकाः वदन्ति उद्देश्यगत संख्यायाः अविवक्षितत्वं, विधेय विशेषण संख्यायाः विवक्षितत्वम्। उद्देश्यगत संख्यायाः अविवक्षितत्वं, विधेय विशेषण संख्यायाः विवक्षितत्वं मीमांसकाः स्वीकुर्वन्ति। वैयाकरणाः वदन्ति एवं नास्ति। लक्ष्यानुरोधात् संख्यायाः विवक्षितत्वम् अविवक्षितत्वं च वर्तते। लक्ष्यानुरोध रूप हेतुना संख्यायाः विवक्षितत्वम् अविवक्षितत्वम् अस्माभिः अंगीकार्यम् इति वैयाकरणाः वदन्ति। इति अनयोर्मध्ये अस्ति भेदः इति एकः पक्षः। वैयाकरणाः वदन्ति यत् लक्ष्यानुरोधात् संख्यायाः विवक्षितत्वम् अविवक्षितत्वम् अस्माभिः स्वीकर्तव्यम् इति वैयाकरणानां राद्धान्तः। तथा च अन्योपि पक्षः कौण्डभट्टेन दत्तः। स च पक्षः अस्ति यत् विधेय विशेषण संख्यायाः विवक्षितत्वं भवेन्नाम, किन्तु उद्देश्यगत संख्यायाः अविवक्षितत्वमेव इति अस्माभिः स्वीकर्तुं न शक्यते। विधेयगत संख्यायाः विवक्षितत्वं भवेन्नाम, विधेय विशेषण संख्यायाः विवक्षितत्वं भवेत्, तन्मतं भवितुमर्हति, जन्मतं मीमांसकानाम् अस्ति। किन्तु उद्देश्यगत संख्यायाः अविवक्षितत्वमेव इति यन्मतमस्ति मीमांसकानां, तन्मतमस्माभिः नाङ्गीक्रियते इति अपरः पक्षः। इति पक्षद्वयमेव अस्मिन् प्रकरणे प्रतिपादितमस्ति। तत्र युक्तिपुरस्सरं हेतुपुरस्सरं मतद्वयं प्रतिपाद्यते। तत्र आदौ मीमांसकानां मतं। मीमांसकाः वदन्ति उद्देश्यगत संख्यायाः अविवक्षितत्वं, विधेय विशेषण संख्यायाः विवक्षितत्वं। तत्र प्रयोगद्वयं प्रमाणत्वेन मीमांसकाः यच्छन्ति। उद्देश्यगत संख्यायाः अविवक्षितत्वम् इत्यत्र प्रयोगं ददाति मीमांसकः यत् गृहं सम्माष्टि इति प्रयोगः एव प्रमाणम्। उद्देश्यगत संख्यायाः अविवक्षितत्वम् इत्यत्र प्रमाणं गृहं सम्माष्टि इति प्रयोग एव प्रमाणम्। कथमिति चेत् गृहं सम्माष्टि, गृह शब्दस्य अर्थः अस्ति पात्रम्। गृहम् इत्यत्र ग्रहाणां
पात्राणां परिमार्जनम् इष्यते। यज्ञगतानि यानि पात्राणि सन्ति तेषां समेषां ग्रहाणाम् अर्थात् पात्राणां परिमार्जनं भवेत्। अस्मात् कारणात् मीमांसकाः वदन्ति यत् ग्रहम् इत्यत्र प्रत्ययेन विभक्तिना जायमाना या एकत्व संख्या तस्याः एकत्व संख्यायाः अविवक्षितत्वम्। यदि अविवक्षितत्वं न स्यात् एकत्व संख्यायाः ग्रहम् इत्यत्र विद्यमाना या एकत्व संख्या तस्याः एकत्व संख्यायाः यदि अविवक्षितत्वं न स्यात् तर्हि यज्ञगतानां समेषां पात्राणां ग्रहाणाम् अर्थात् पात्राणां परिमार्जनम् इष्यते तन्न सिद्धेत्। एकस्यैव ग्रहस्य पात्रस्य सम्मार्जनं स्यात्। इष्यते तु समेषां ग्रहाणां पात्राणां परिमार्जनम्। अतः समेषां पात्राणां परिमार्जनं भवेत्। तदर्थम् उद्देश्यभूतं ग्रहमस्ति। तद्गत उद्देश्यगत या एकत्व संख्या वर्तते तस्याः संख्यायाः अविवक्षितत्वम्। अतः ग्रहं सम्माष्टिति प्रयोगानुरोधात् उद्देश्यगत संख्यायाः अविवक्षितत्वम् इति ते वदन्ति। तथा च ते मीमांसकाः वदन्ति विधेय विशेषण संख्यायाः विवक्षितत्वम् इत्यत्र प्रमाणम् अस्ति मीमांसकानां मते पशुना यजेत्। पशुना यजेत् इति वाक्यम् अस्ति। तत्र पशुना यजेत् इति वाक्यस्य अर्थः अस्ति एक पशुकर्णकयागेन इष्टं भावयेत्। तो अत्र पशुः विधेयः अस्ति। विधेये टा विभक्ति अस्ति। टा विभक्तिना जायमाना संख्या एकत्व संख्या। एकत्व संख्या विवक्षिता अस्ति। अतएव एक पशुकर्णक यागेन एव इष्टिर्भवति। अनेक पशुकर्णक यागेन इष्टिर् न भवति। यतो हि अत्र विधेयः यः पशुः अस्ति तत्र विशेषणभूता विधेयः पशुः अस्ति। विधेये विशेषणभूता संख्या एकत्व संख्या अस्ति। तस्याः एकत्व संख्यायाः विवक्षितत्वम्। विधेय विशेषण संख्यायाः विवक्षितत्वम् अस्मात् कारणादेव एक पशुकर्णक यागेनैव अदृष्ट सिद्धिर्भवति। यदि विधेयगत संख्यायाः विवक्षितत्वं नाङ्गीक्रियेत तर्हि अनेक पशुकर्णक यागेनापि इष्ट सिद्धि स्यात्। किंतु अनेक पशुकर्णक यागेन इष्ट सिद्धिर्न भवति। अस्मात् कारणात् मीमांसकाः वदन्ति उद्देश्यगत संख्यायाः अविवक्षितत्वं विधेयगत संख्यायाः विधेय विशेषण संख्यायाः विवक्षितत्वम् इति मीमांसकानां मतम्। इति मीमांसकानां राद्धान्तः। वैयाकरणाः अत्र वदन्ति कि अयि भो उद्देश्यगत संख्यायाः अविवक्षितत्वं भवद्भिः स्वीक्रियते तन्न सम्यक्। कथमिति चेत् यतो हि धातोः इति एकं सूत्रमस्ति। धातोः प्रत्ययाभिधीयन्ते। तर्हि धातुः उद्देश्यभूतः अस्ति। उद्देश्यभूतः यः धातुः तत्र धातोः इत्यत्र एकवचनमस्ति। तो उद्देश्यभूतः यः धातुः अस्ति तत्र एकत्व संख्या वर्तते। तो उद्देश्यगत एकत्व संख्या या वर्तते सा एकत्व संख्या विवक्षिता अस्ति। यदि धातुः इत्यत्र एकत्व संख्या विवक्षिता न स्यात्
तर्हि अनेकेभ्यः धातुभ्यः इत्यर्थोऽपि स्यात्, इत्यर्थः स्यात्। अनेकेभ्यः धातुभ्यः अनेके प्रत्ययाः स्युः, अनेकेभ्यः धातुभ्यः एक प्रत्यापत्ति स्यात् इति दोषः स्यात् यदि उद्देश्यगत संख्यायाः अविवक्षितत्वमेव इति स्वीक्रियेत। अतः उद्देश्यगत संख्यायाः अविवक्षितत्वमेव इति वक्तुं न शक्यते। उद्देश्यगत संख्यायाः लक्ष्यानुरोधात् तन्त्रत्वमपि, तन्त्रत्वम् अर्थात् विवक्षितत्वम्, अतन्त्रत्वम् अर्थात् अविवक्षितत्वम्। गृहं सम्माष्टित्य इति लक्ष्यानुरोधात् उद्देश्यगत संख्याया अविवक्षितत्वं, धातोः इति प्रयोगानुसारात् उद्देश्यगत संख्याया विवक्षितत्वम्। अतः उद्देश्यगत संख्यायाः अविवक्षितत्वमेव इति मीमांसकाः यद् वदन्ति तन्मतमस्माभिः न स्वीक्रियते, अस्माभिः वैयाकरणैः न स्वीक्रियते। इति एतत् सर्वम् आदाय एव वैयाकरणभूषणसारस्य संख्याविवक्षा प्रकरणे लिखति कौण्डभट्टः। लक्ष्यानुरोधात् संख्यायाः तन्त्रातन्त्रे मतो यतः, तन्त्रातन्त्रे लक्ष्यानुरोधात् संख्यायाः तन्त्रातन्त्रे मते यतः पस्वेकत्वादि हेतूनाम् आश्रयणम् अनाकरम्। लक्ष्यानुरोधात् संख्याया लक्ष्यानुरोधात् तन्त्रत्वम् अतन्त्रत्वं, तन्त्रञ्च अतन्त्रञ्च इति तन्त्रातन्त्रे मते स्तः विवक्षितत्वम् अविवक्षितत्वं लक्ष्यानुरोधात् वर्तते। गृहं सम्माष्टि हेतूनाम् आश्रयणम् अनाकरम्। गृहं सम्माष्टि हेतूनाम् उपस्वेकत्वादि हेतूनाम् आश्रयणम् अनाकरम्। अत्र वदति पस्वेकत्वादि हेतूनाम् आश्रयणम् अनाकरम्, अर्थात् पस्वेकत्वादि हेतूनाम् आश्रयणं यदस्ति तद् न अस्माकं सिद्धान्तः। अयं भावः यत् संख्यायाः लक्ष्यानुरोधादेव तन्त्रत्वम् अतन्त्रत्वं, तन्त्रत्वं विवक्षितत्वम् अतन्त्रत्वम् अविवक्षितत्वं स्वीक्रियते। पशुना यजेत इत्यत्र विधेयगत संख्यायाः विवक्षितत्वम् इति मया प्रतिपादितं, सकैः स्वीक्रियते, अस्माभिः अपि स्वीक्रियते। किन्तु पशुना यजेत इति हेतुना सर्वत्रैव विधेयगत संख्यायाः विवक्षितत्वमेव इति वक्तुं न शक्यते। तत्र एकं सूत्रम् अस्ति, रदाभ्यां निष्ठातो नः पूर्वस्य च दः। अत्र नः इत्यत्र रेफ दकाराभ्यां परः जः निष्ठातकारः तस्य नकारः भवति, तथा पूर्वः जः दकारः भवति तस्यापि स्थाने नकारो भवति। तो भिद प्लस न इत्यत्र भिद प्लस त इत्यवस्थायां भिद धातो अक्त प्रत्ययकृते सति भिद प्लस त इत्यवस्थायां निष्ठातकारः ज अस्ति, तत्र निष्ठातकारस्य स्थाने नकारः भवति रदाभ्यां निष्ठातो नः इत्सूत्रेण, तथा पूर्वः जः दकारः अस्ति तस्यापि स्थाने नकारः भवति। तर्हि रदाभ्यां निष्ठातो नः इत्यत्र एकवचनमस्ति। तर्हि एकवचनमस्ति यदि और तथा च न इति नकारः विधेयः अस्ति, नकारः विधेयः अस्ति और विधेय विशेषण संख्या अस्ति एकत्व संख्या। विधेय विशेषण एकत्व संख्या अत्र विवक्षिता नास्ति। यदि विधेयगत संख्या अत्र विवक्षिता स्यात् तर्हि नकारद्वय लाभो न स्यात्। भिन्नः इति इत्यत्र नकार भिद प्लस त बराबर भिन्नः इत्यत्र नकारद्वय लाभो भवति।
निष्ठातकारस्य स्थानेपि नकारः, धातोः ज दकारः अस्ति तस्यापि स्थाने नकारः भवति, नकारद्वयं भवति अत्र। तर्हि नकारत्वे लाभो न स्यात्। यदि विधेयगत संख्यायाः सर्वत्र विवक्षितत्वमेव यदि स्यात् तर्हि नकारद्वये लाभो न स्यात् इति एकः हेतुः। अपरश्च हेतुः अस्ति आद्गुणः इति एकं सूत्रमस्ति। गुणः इत्यत्र एकवचनमस्ति। तर्हि गुणः इत्यत्र यद् एकवचनमस्ति, या एतत् एकत्वसंख्या अस्ति तस्याः एकत्वसंख्यायाः यदि विवक्षितत्वं स्यात्, गुणः इति विधेयः अस्ति। ध्यानं देयं कि गुणः आद्गुणः इत्यत्र गुणः इति विधेयः अस्ति। गुणः इति विधेयभूतं पदं, गुणः एव विधेयः, अतः अगुणः इत्यत्र एकवचनमस्ति। तर्हि विधेये विशेषणभूता संख्या अस्ति एकत्वसंख्या। गुणरूप यत् विधेयभूतं पदमस्ति, गुणविधेयभूतं यत् पदमस्ति तत्र एकत्वसंख्या विशेषणीभूता या एकत्वसंख्या अस्ति, सा च एकत्वसंख्या यदि विवक्षिता स्यात् तर्हि एक गुणः एव भविष्यति इति लाभः स्वयमेव भविष्यति। तर्हि एकः पूर्वपरयोः इत्यत्र एकग्रहणस्य वैयर्थापत्तिः स्यात्। अतः गुण आद्गुणः इत्यत्र गुणः इति एकत्वसंख्यायाः विवक्षितत्वं नास्ति। यदि विवक्षितत्वं स्यात् तर्हि एकः इत्यत्र एकग्रहणस्य वैयर्थापत्तिः। अतः आद्गुणः तथा च रदाभ्यां निष्ठातु न पूर्वस्य च न आद्गुणः इति द्वयोः सूत्रयोः अनुरोधेन विधेयविशेषणसंख्यायाः विवक्षितत्वमेव इति वक्तुं न शक्यते। अत्र विधेयभूतायाः संख्यायाः नकारोत्तरवर्तिनी या एकत्वसंख्या तदाभ्यां निष्ठातु न इत्यत्र नकारोत्तरवर्तिनी या एकत्वसंख्या, आद्गुणः इत्यत्र गुणोत्तर विद्यमाना या एकत्वसंख्या, तस्याः एकत्वसंख्यायाः यदि विवक्षितत्वं स्यात् तर्हि आद्गुणः इत्यत्र यदि विवक्षितत्वं स्यात् एकग्रहणस्य वैयर्थापत्तिः एकः पूर्वपरयोः इति सूत्रे, तथा च न इत्यत्र यदि एकत्वसंख्यायाः विवक्षितत्वं स्यात् तर्हि नकारद्वये लाभो न स्यात्। अतः विधेयविशेषणसंख्यायाः विवक्षितत्वमेव इति मीमांसकानां जन्मतं तन्मतमपि अस्माभिः न स्वीक्रियते, न अस्मत् सिद्धान्तः। तदेव उक्तं पस्वेकत्वादि हेतूनाम् आश्रयणम् अनाकरम्। अनाकरम् अर्थात् न अस्मत् सिद्धान्तः। अस्माकम् आकरः नास्ति, अस्माकं भाष्य प्रमाणं नास्ति तथा। अतः उद्देश्यगतसंख्यायाः अविवक्षितत्वमेव विधेयविशेषणसंख्यायाः विवक्षितत्वमेव इति मीमांसकानां मतम् अस्माभिः न स्वीक्रियते इति एकः पक्षः कौण्डभट्टेन दत्तः। इदानीं द्वितीयः पक्षः प्रदीयते कौण्डभट्टेन। द्वितीयः पक्षः अयमस्ति, भवेन्नाम विधेयगतसंख्यायाः विधेयविशेषणसंख्यायाः विवक्षितत्वं भवेन्नाम तद् भवितुमर्हति, किन्तु उद्देश्यगतसंख्यायाः विवक्षितत्वमेव इति वक्तुं न शक्यते। तन् अपरं मतमस्ति। कथं विधेयभूतसंख्यायाः विवक्षितत्वम् अस्माभिः अपि स्वीकर्तुं शक्यते, अस्मात् कारणात् स्वीकर्तुं शक्यते। विधेयभूतसंख्यायाः विधेयविशेषणसंख्यायाः यदि विवक्षितत्वमेव स्यात् तर्हि रदाभ्यां निष्ठातो नः आद्गुणः
इति प्रमाणद्वयम् अस्माभिः वैयाकरणैः दत्तम्। तद् प्रमाणम् अन्यथा क्रियते। रदाभ्यां निष्ठातो न पूर्वस्य च द इत्यत्र नकारद्वय लाभो न स्यात् इत्येव दोषः दत्तः अस्माभिः मीमांसकानां मते। अस्य समाधानं कर्तुं शक्यते। कथमिति चेत् अत्र रदाभ्यां निष्ठातो न पूर्वस्य च द इत्यत्र चकारद्वयमस्ति, चकारः अस्ति। रदाभ्यां निष्ठातो न पूर्वस्य च द च इति पदं दत्तमस्ति। तच्चकारेण समुच्चयः क्रियते नकारस्य, अर्थात् चकारेणैव वाक्यद्वयं भवति। एकं वाक्यं भवति रदाभ्यां निष्ठातो न इति एकं वाक्यम्। अनेन निष्ठातकारस्य नकारो भविष्यति। अपरं वाक्यं भवति चकारेण वाक्यभेदः सूत्रे जायते। अपरं वाक्यं भवति पूर्वस्य च दः, तर्हि अत्र चेन नकार आगमिष्यति। तेन अत्रापि पूर्वस्य दः दकारस्य स्थाने नकारः भवति इत्यर्थलाभो भविष्यति। तर्हि वाक्यभेदेनैव नकारद्वयलाभो भविष्यति। अतः रदाभ्यां निष्ठातो नः पूर्वस्य च द इति नकारद्वयलाभो न स्यात् इति हेतुना विवक्षितत्वमेव इति जन्मीमांसकानां मतं तन्मतं स्वीकर्तुं न शक्यते इत्यस्य नथा सिद्धि क्रियते। तथा च आद्गुणः इत्यत्र पूर्वपरयोः इत्यनेन तत्र स्थानी द्वयं भवति। यत्र आद्गुणः इत्यादिना गुणः भवति तत्र स्थानी द्वयं भवति। तद्वयोः स्थानिनोः स्थाने आदेशद्वयं मा भूत् तदर्थमेव एकः पूर्वपरयोः इत्यत्र एकग्रहणं कृतमस्ति। अस्मात् कारणात् आद्गुणः इत्यनेनापि विवक्षितत्वमेव इति मतं निराकर्तुं न शक्यते। मीमांसकानां मतं निराकर्तुं न शक्यते। तथा च यदि विधेयगत संख्यायाः विवक्षितत्वमेव इति न स्वीक्रियते तर्हि शुद्ध्युपास्य इत्यत्र अनन्तयकारापत्तिः स्यात्। अनन्तयकारादेश रूपस्य आपत्तिः स्यात्। शुद्ध्युपास्य इत्यत्र शुद्धि-उपास्य इत्यवस्थायाम् इको यणच् इति सूत्रेण यणादेशो भवति। यण इत्यत्र प्रथमा व्यक्ति अस्ति, एकवचनमस्ति। यदि एकत्व संख्या यदि विवक्षिता न स्यात् तर्हि अनन्तयणापत्तिः स्यात्। अतः विधेय विशेषण संख्यायाः विवक्षितत्वमेव इति अस्माभिः अपि स्वीकर्तुं शक्यते। अतः विधेय विशेषण संख्यायाः विवक्षितत्वं भवेन्नाम इत्यपि पक्षः अस्ति वैयाकरणानाम् इति पक्षः। तर्हि अस्मात् हेतोः इदानीं यावन्तः हेतवः मया ये दत्ताः तस्मात् हेतुः किं भवति? विधेयगत संख्यायाः विधेय विशेषण संख्यायाः विवक्षितत्वमेव इति मतं निराकर्तुं न शक्यते। अतः विधेय विशेषण संख्यायाः अतः पशुनायजेत इत्यादिना विधेयगत संख्यायाः विधेय विशेषण संख्यायाः विवक्षितत्वम् इति स्वीकर्तुं शक्यते। किन्तु ग्रहं सम्माष्टि हेतुना उद्देश्यगत संख्यायाः अविवक्षितत्वमेव इति मीमांसकानां मतम् अस्माभिः नाङ्गीक्रियते इति द्वितीयः पक्षः इति सिद्धान्तः क्रियते कौण्डभट्टेन। तदेव
पादयन् आह कौण्डभट्टः विधेये भेदकं तंत्रम् अन्यतो नियमो नहि ग्रहैकत्वादि हेतूनाम् आश्रयणम् अनाकरम्। विधेये भेदकम तंत्रम, विधेये भेदकम अर्थात विशेषणम, विधेये विशेषणम जत भवति विधेय विशेषण भूताया संख्या भवति सा संख्या तंत्रम अर्थात सा संख्या विवक्षिता स्यात् भवेन् नाम सा संख्या विवक्षिता स्यात्। किंतु अन्य जो नियम अस्ति स नियम अस्माभिः न स्वीक्रियते अर्थात ग्रहं सम्माष्टि इति हेतुना उद्देश्यगत संख्याया अविवक्षितत्वमेव इति स्वीकर्तुं न शक्यते। कथमिति चेत् तदेव उच्यते कि ग्रहैकत्वादि हेतूनाम् आश्रयणम् अनाकरम्। ग्रहैकत्वादि हेतूनां ग्रहं सम्माष्टि इति हेतुना उद्देश्यगत संख्यायाः अविवक्षितत्वमेव इति मीमांसकानां मतम् अस्माभिः वैयाकरणैः स्वीकर्तुं न शक्यते। कथं धातुः इत्यत्र धातुः इति उद्देश्यमस्ति, तत्र एकत्व संख्या अस्ति, सा च एकत्व संख्या विवक्षिता अस्ति। अस्मात् कारणात् अनेकेभ्यः धातुभ्यः प्रत्ययः न भवति, एकस्मात् धातोः एव प्रत्ययः भवति। यतोहि उद्देश्यगत संख्या धातुः इत्यत्र उद्देश्यगत या एकत्व संख्या वर्तते सा एकत्वगत संख्या विवक्षिता अस्ति। अतः उद्देश्यगत संख्यायाः अविवक्षितत्वमेव इति मीमांसकानां मतमस्माभिः स्वीकर्तुं न शक्यते। लक्ष्यानुरोधादेव उद्देश्यगत संख्याया विवक्षितत्वम् अविवक्षितत्वम् अस्माभिः स्वीक्रियते इत्येव अस्माकं वैयाकरणानाम् आशयः अस्ति। रदाभ्याम् इत्यत्र नकारत्वे लाभः कथं स्यात् तदर्थम् उच्यते। रदाभ्यां वाक्यभेदेन नकारत्वे लाभतः क्षतिर्नैवास्ति तंत्रत्वे विधेये भेदकस्य तु। अर्थात विधेय विशेषण संख्यायाः विवक्षितत्वे क्षतिर्नास्ति। रदाभ्यां निष्ठा तु न पूर्वस्य च इत्यादौ नकारत्वे लाभः कथं तदानीम् उच्यते रदाभ्यां वाक्यभेदेन नकारत्वे लाभतः। वाक्यभेदेन अर्थात रदाभ्यां निष्ठा तु न पूर्वस्य च इत्यत्र चकारः कृतः अस्ति, चकार ग्रहण सामर्थ्यात् वाक्यद्वयं क्रियते। वाक्यद्वयेनैव नकारद्वय लाभो भविष्यति। अतः विधेय विशेषण संख्याया विवक्षितत्वे तंत्रत्वे क्षतिर्नास्ति इत्यपि पक्षः कौण्डभट्टेन दत्तः इति संख्या विवक्षा निर्णयः इत्येव उक्त्वा विरमामि। धन्यवादः। अस्तु।